ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् चतुर्विंशतितमं दशकम् प्रह्लादचरितवर्णनम्। हिरण्याक्षे पौत्रि प्रवरवपुषा देव भवता हते शोकक्रोध क्लपितधृतिरेतस्य सहजः। हिरण्यप्रारम्भकशिपुरमराराति सदसि प्रतिज्ञामातेने तव किल वधातं मधुरिपो विधातारं सकलु तपसिद्वानचिरतः पुरः साक्षात् कुर्वन् सुरनरमृगाद्यैरनिधनम् वरल्लब्ध्वा दृप्तो जगदिह भवन्नायकमिदम् परिक्षुन्तन्निन्द्रादहरत दिवन् त्वामगणयन् निघन्तुं त्वां भूयस्तव पदमवाप्तस्य रिपोः बहिर्दृष्टेरन्तर्धृतितहृदये सूक्ष्मवपुषा नदन्नुच्चैस्तत्राप्यखिलभुवनान्ते च मृगयन् भियायातं मत्वा सकलु जितकाशीनिवृत्तेम्। हतोऽस्य प्रह्लादः समजनिसुतो गर्भवसतौ मुनेर्वीणापानेरधिगत भवद्भक्तिमहिमा स वै जात्या दैत्यः शिशुरपि समेत्य त्वयिरतिम् गतस्त्वद्भक्तानां वरद परमोदाहरणताम् सुरारीणां हास्यन् तव चरण दास्यन् निज सुते स दृष्ट्वा दुष्टात्मा गुरुभिरसि शिक्षक्षिरममुम् गुरुप्रोक्तं चासाविधमिदमभद्राय दृढमित्यपाकुर्वन् सर्वं तव चरणभक्त्यैव ववृधे अधीतेषु श्रेष्ठं किमिति परिपृष्टेऽथ तनये भवद्भक्तिवर्यामभिगदति पर्याकुलधृतिः गुरुभ्यो रोषित्वा सगजमतिरस्येऽभिविदन् वधोपायानस्मिन् व्यतनुत भवत्पादशरणे सशूलैराविद्धः सुबहुमथितो दिग्गजगणैः महासर्पैदष्टोऽप्यनशनकराहारविदुतः गिरीन्द्रावक्षिप्तो यः परमात्मन्नहि विभो त्वयि न्यस्तात्मत्वात् किमपि न निपीडामभजत शङ्काविष्टः स पुनरतिदुष्टोऽस्य जनकः गुरुत्यातद्गेहे किल वरुणपाशैस्तमरुणत् गुरोश्चासान्निध्ये स पुनरनुगान्धैकतनयान् भवद्भक्तेस्तं तत्त्वं परममपि विज्ञानमशिषत् पिता शृण्वन् बालप्रकरमखिलन् त्वत्स्तुतिपरम् रुषान्धः प्राहैनं कुलहतकस्ते बलमिति बलं मे वैकुण्ठस्तव च जगतां चापि सबलं स एव त्रैलोक्यं सकलमिति धीरोऽयमगदीत् हरे क्वासौ सकलजगदात्मा हरिरिति प्रभिन्ते स्मस्तम्भं चलितकरबालोदिति सुतः अतः पश्चाद् विष्णो न हि वदितुमीशोऽस्मि सहसा कृपात्मन् विश्वात्मन् पवनपुरवासिन् मृडय माम् इति श्रीमन्नारायणीये प्रह्लादचरितवर्णनं नाम चतुर्विंशतितमं दशकं समाप्तम्।
नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयम् पञ्चविंशतितमं दशकम् नरसिंहावतारवर्णनम् स्तम्भे घट्टयतो हिरण्यकशिपो कर्णौ समाचूर्णयन् आघूर्णज्जगदण्डकुण्डकुहरो घोरस्तवाभूद्रवः श्रुत्वायं किल दैत्यराजहृदये पूर्वं कदाप्यश्रुतम् कम्पः सम्पपात चलितोऽप्यम्भोजभूर्विष्टरात् दैत्ये दिक्षु विसृष्टचक्षुषि महासम्रम्भिणी स्तम्भतः सम्भूतन्न मृगात्मकन्न मनुजाकारौ वपुस्ते विभो किं भीषणमेतदद्भुतमिति व्युद्भ्रान्तचित्ते सुरे विस्फूर्जद्धवलोग्ररोम विकसद्वर्ष्मा समाजृम्भताः तप्तस्वर्ण सवर्ण घूर्णदतिरूक्षाक्षं सठाकेसर प्रोत्कम्प प्रणिकुम्भिताम्बरमो जीयात वेदौ वपुः व्यातौ व्यात्तमहादरी सखमुखं खड्गोग्रवल्कन्मः जिह्वा निर्गमदृश्यमानसुमखादंश्रायुगोटामरम् उत्सर्गबलिभङ्गभीषणहनु ह्रस्वस्थवीयस्तर ग्रीवं वीवरदोषतोद्गथनक क्रूरांशु दूरोल्बलम् व्योमोल्लङ्घिघनाघनोपमघन प्रध्वान निर्धावित स्पर्धालु प्रकरन्नमामि भवतस्तन्नारसिंहौ वपुः नूनौ विष्णुरयन् निहन्यमुमिति भ्राम्य गदाभीषणम् दैतेन्द्रं समुपाध्रवन्तमधृता धूर्भ्यां पृथुभ्याममुम् वीरो निर्गलितोऽथ खड्गफलकौ गृह्णन् विचित्रश्रमान् व्यावृण्वन् पुनरापपात भुवनग्रास्तोऽत्यतन्त्वामहो भ्राम्यन् तन्दितिजाधमं पुनरपि प्रोद्धृत्य धूर्भ्यां च वात् द्वारेथोरुयुगे निपात्य नखरान् व्युत्थाय वक्षो भुवि निर्भिन्दन्नधिगर्भ निर्भरगलत्रक्ताम्बुबद्धोत्सवम् पायं पाय उदैरयो बहुजगत्संहारि सिंहारवान् त्यक्त्वा तं हतमाशु रक्तलहरी सिक्तो न मद्वर्ष्मणि प्रत्युत्पत्य समस्तदैत्यपटलिञ्चाखाद्यमाने त्वयि भ्राम्यद्भूमिविकम्पिताम्बुधिकुलौ व्यालोलशैलोत्करम् प्रोत्सर्पत्पचरं चराचरमहो दुःस्थामवस्थान्धदौ तावन्मांसवपाकरालवपुषं घोरान्त्रमालाधरम् त्वामध्ये सबमिद्धकोपमुषितं गुर्वारवम् अभ्येतुं न शाख कोऽपि भुवने दूरे स्थिता भीरवः सर्वे शर्वविरिञ्च वासवमुखा प्रत्येकमस्तोषत भूयोऽप्यक्षतरोषधाम्नि भवति ब्रह्माख्यया बालके प्रसादे पदयो नमत्यभये कारुण्यभाराकुलः शान्तस्त्वङ्करमस्य मूर्ध्नि समधा स्तोत्रैरथोद्गायतः तस्या कामधियोऽपि ते निधवरल्लोकाय चानुग्रहम् एवन्नाटितरौद्रचेष्टित विभो शीतापनीयाभिध श्रुत्यन्तस्फुटगीत सर्वमहिमन्नत्यन्तशुद्धाकृते
तत्तादृङ्निखिलोत्तरं पुनरघो कस्त्वां परो लङ्घये प्रह्लादप्रिय हे मरुत्पुरपते सर्वामयात् पाहि माम् ये श्रीमन्नारायणीये नरसिंहावतारवर्णनन् नाम पञ्चविंशतितमं दशकं समाप्तम् नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते।